పరబ్రహ్మణే నమః. మానవ జీవితం ఎప్పుడూ కూడా అది ఏ స్థాయిలో ఉన్న వారైనప్పటికీ మంచి జ్ఞానము చక్కటి ఆనందం ఈ రెండు కావాలి అని కోరుకుంటారు. అలా కోరుకోవాలి కూడా. ఆ రెండింటిని ఇచ్చేటటువంటి పరమాత్మ విద్యాధినాథుడు, జ్ఞానాధినాథుడు శ్రీ హయగ్రీవ పరమాత్మ. పరమాత్మ శ్రీమన్నారాయణ యొక్క అపురూపమైనటువంటి అవతారాలలో హయగ్రీవ స్వామి యొక్క అవతారం కూడా జ్ఞానాన్ని ఇవ్వడం కోసం అవతరించినటువంటిది. కనుక లక్ష్మీ హయగ్రీవ స్వామి యొక్క అనుగ్రహం ఉంటే మనందరం కూడా అటువంటి దివ్య ఫలితాలను పొందగలుగుతాం. హయగ్రీవ స్వామి యొక్క స్తోత్రాన్ని వేదాంత దేశికుల వారు అనుగ్రహించారు. చాలా చక్కటి స్తోత్రం. ఈ స్తోత్రాన్ని ప్రతిరోజు విద్యార్థులైతే మరీ తప్పనిసరిగా శ్రవణం చేయడం, అలాగే కలిపి పఠించటం చేస్తే అద్భుతమైనటువంటి ఫలితాలు, చక్కటి జ్ఞానం, ఆనందం, చేసేటటువంటి వృత్తిలో అఖండ విజయాలు, ప్రధానంగా విద్య. చక్కగా ఆసక్తితోటి చదవడం మొదలు పెడతారు పిల్లలు. కనుక ఈ స్తోత్రాన్ని అస్సలు విడవకుండా ప్రతిరోజు కూడా మనం పఠిద్దాం. శ్రీ హయగ్రీవ పరబ్రహ్మణే నమః. ముందుగా వేదాంత దేశికుల వారిని స్మరించి తర్వాత స్తోత్రాన్ని పఠించుకుంటాం. శ్రీమాన్ వెంకటనాథార్యః కవితార్కిక కేసరీ వేదాంతాచార్యవర్యో మే సన్నిధత్తాం సదా హృది. జ్ఞానానందమయం దేవం నిర్మలస్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవం ఉపాస్మహే. జ్ఞానానందమయం దేవం నిర్మలస్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవం ఉపాస్మహే. స్వతసిద్ధం శుద్ధస్ఫటిక మణిభూభృత్ ప్రతిభటం సుదాసద్రీచీభిః ద్యుతిభిరవదాత త్రిభువనం అనంతైః త్రయంతైః అనువిహితహేషాహలహలం హతాశేషావద్యం హయవదనమీడీ మహిమహః. సమాహారసామ్నాం ప్రతిపదమృజాం థామయజుషాం లయప్రత్యూహానాం లహరివితతిర్బోధజలధేః. కథాదర్పక్షుభ్యత్ కథకకులకోలాహలభవం హరత్వంతర్ద్వాంతం హయవదనహేషాహలహలః. ప్రాచీ సంధ్యా కాచిదంతర్నిశాయాః ప్రజ్ఞాదృష్టేః అంజనశ్రీరపూర్వా. వక్త్రీ వేదాన్ భాతు మే వాజివక్త్రా వాగీసాఖ్యా వాసుదేవస్య మూర్తిః. విశుద్ధ విజ్ఞాన ఘనస్వరూపం విజ్ఞాన విశ్రాణన బద్ధదీక్షం దయానిధిం దేహభృతాం శరణ్యం దేవం హయగ్రీవం అహం ప్రపద్యే.
अपौरुषेयैरपि वाक्प्रपञ्चैः अद्यापि ते भूतिमदृष्टपाराम् स्तुवन्नहं मुग्धैति त्वयैव कारुण्यतो नाथकटाक्षणीयः दाक्षिण्यरम्या गिरिशस्यमूर्तिः देवी सरोजासन धर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः मन्दो भविष्यन्नियतम् विरिञ्चः वाचाम् निधेर्वञ्चित भागधेयः दैत्यापनीतान् दययैव भूयोऽपि अध्यापयिष्यो निगमान्न चेत्त्वम् वितर्कडोलाम् व्यवधूय सत्त्वे बृहस्पतिम् वर्तयसे यतस्त्वम् तेनैव देवत्रिदशेश्वराणाम् अस्पृष्टडोलायितमाधिराज्यम् अग्नौ समिद्दार्चिषि सप्ततन्तः आतस्तिवान् मन्त्रमयम् शरीरम् अखण्डसारैर्हविषाम् प्रदानैः आप्यायनम् व्योम सदाम् विधत्से यन्मूलमीधृक् प्रतिभाति तत्त्वम् या मूलमाम् नायमहाद्रुमाणाम् तत्त्वेन जानन्ति विशुद्ध सत्त्वाः त्वामक्षरामक्षरमातृकान्ते अव्याकृताद्व्याकृतवानसि त्वम् नामानि रूपाणि च यानि पूर्वम् शंसन्ति तेषाम् चरमाम् प्रतिष्ठाम् वागीश्वरत्वाम् त्वदु प्रज्ञवाचः मुग्धेन्दुनिश्यन्दविलोभनीयाम् मूर्तिम् तवानन्दसुधा प्रसूतिम् विपश्चितश्चेतसि भावयन्तः वेलामुदारामिव दुग्धसिन्धोः मनोगतम् पश्यति यः सदा त्वाम् मनीषिणाम् मानसराजहंसम् स्वयम् पुरोभावविवादभाजः किम् कुर्वते तस्य गिरो यथार्हम् अपि क्षणार्थम् कलयन्ति ये त्वाम् आप्लावयन्तम् विशदैर्मयूखैः वाचाम् प्रवाहैरनिवारितैस्ते मन्दाकिनीम् मन्दयितुम् क्षमन्ते स्वामिन् भवध्यानसुधाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेष्विवानन्दधुमम् कुरन्तम् स्वामिन् प्रतीचा हृदयेन धन्याः त्वध्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोधिमन्तः पयोभिरक्ष्णाम् परिवाहयन्ति
त्वैरानुभावास्त्वदधीन भावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितो नाथ तरन्ति मायाम् वैहारिके मोहन पिञ्चिकान्ते प्राग् निर्मितानां तपसां विपाकाः प्रत्यग्रनिश्रेयस सम्पदो मे समेधि शिरं स्तव पाद पद्मे संकल्प चिन्तामणयः प्रणामाः विलुप्त मूर्धन्य लिपिक्रमाणाम् सुरेन्द्र चूडापदलालितानाम् त्वदङ्घ्रिराजीवरजकणानाम् भूयान् प्रसादो मयिनाथ भूयात् परिस्फुरन्नूपुरचित्रभानो प्रकाशनिर्धूततमोऽनुषङ्गाम् पदद्वयीन्ते परिचिन्महेन्तः प्रबोधराजीव विभात सन्ध्याम् त्वत्किङ्करालङ्करणोचितानाम् त्वयैव कल्पान्तरपालितानाम् मञ्जुप्रणादम् मणिनूपुरम् ते मञ्जूषिकाम् वेदगिराम् प्रतीमः सञ्चिन्तयामि प्रतिपादशास्थान् सन्धुक्षयन्तम् समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभम् व्याख्यानमुद्रा मधुरम् करन्ते चित्ते करोमि स्फुरिताक्षमालम् सव्येतरम् नाधकरम् त्वदीयम् ज्ञानामृतोदम् च न लम्पटानाम् लीलाघटीयन्त्रमिवाश्रितानाम् प्रबोधसिन्धोररुणैः प्रकाशैः प्रवाणसङ्घातमिवोद्वहन्तम् विभावयेदेव सपुस्तकम् ते वामम् करम् दक्षिणमाश्रितानाम् तमांसि भित्त्वा विशदैर्मयूखैः सम्प्रीणयन्तम् विदुषश्च पोरान् निशामये त्वाम् नवपुण्डरीके शरद्घने चन्द्रमिव स्फुरन्तम् दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचरा कटाक्षाः श्रोत्रेषु पुंसामृतम् क्षरन्तीम् सरस्वतीम् संश्रितकामधेनुम् विशेषवित्पारिषदेषु नाथा विदग्धवोष्ठी समराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः त्वाम् चिन्तयन् त्वन्मयताम् प्रपन्नः त्वामगृणन् सिद्धमयेन धाम्ना स्वामिन् समाजेषु समेधिशीय स्वच्छन्दवादाहवबद्धसूरः नानाविधानामगतिकलानाम् न चापि तीर्थेषु कृतावतारः ध्रुवम् तवानाथ परिग्रहायाः
नवम नवम पात्रमिदं दयायाः अकम्पनीयान्यपनीति भेदैः अलङ्कृशीरन् हृदयं मदीयम् शङ्काकलं कापगमोज्ज्वलानि तत्त्वानि संयञ्चि तव प्रसादात् व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषन्नः अम्लान श्रीयमृत विशदैयंशिभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसेवागधीशः व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषन्नः अम्लान श्रीयमृत विशदै अंशिभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसेवागधीशः वागर्धसिद्धिहेतोः पठत हयग्रीव संस्तुतिम् भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेताम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः सर्वं श्रीहयग्रीवार्पणमस्तु।